नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य तृतीय भागस्य षष्ठाध्यायस्य प्रश्नोत्तरस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। न हि रसादृते कश्चिदर्थः प्रवर्तते इति वचनं कस्य भवति? भरतस्य। रसनिष्पत्ति सूत्रम किम? विभावानुभाव व्यभिचारी भाव संयोगाद् रसनिष्पत्ति। रसनिष्पत्ति कस्माज्जायते? विभावानुभाव व्यभिचारी भाव संयोगाद् रसनिष्पत्ति जायते। रसनिष्पत्तेः दृष्टान्तः कः? यथा नाना व्यंजन औषध द्रव्य संयोगात् रसनिष्पत्तिर्भवति तथैव रसनिष्पत्तिर्जायते। नाना भावोपमात् कस्य निष्पत्तिः जायते? रसस्य। गुणादिभिर्द्रव्यैः व्यंजनैरौषधिभिश्च कति रसानाम् उत्पत्तिर्जायते? षड्रसानाम्। नाना भावोपहित स्थायिनः भावेभ्यः केषाम् उत्पत्तिर्जायते? रसानाम्। कस्मादयं रसः भवति? आस्वाद्यत्वात्। रसः कथम आस्वाद्यते? यथा नाना सम्मिलितान्न भुञ्जनाकाले सहृदयलोकाः रसास्वाद्यन्ते आनन्दं च अनुभवन्ति तथैव वाचिक आंगिक सात्विकैः नाना भावाभिनय्य व्यंजित स्थायी भावं सहृदय दर्शकाः आस्वादयन्ति आनन्दं च अनुभवन्ति। एतादृशं रसमपि नाट्यरसः इत्यपि वदन्ति। नाट्यरसः कः? यथा बहुविध द्रव्य योगेन प्रस्तुत व्यंजनं भुक्त्वा प्रवीणाः जनाः आस्वादनं कुर्वन्ति तथैव अभिनयेन साकं विभाव अनुभाव व्यभिचारी भाव संयोगेन स्थायी भाव संबंधात् सहृदयाः मनाः सहाय्येन यदेवास्वादयन्ति तमेव नाट्ये रसमिति वदन्ति। यथा यथा बहुद्रव्ययुतैर्व्यञ्जनैर्बहुभिर्युतम् आस्वादयन्ति भुञ्जाना भक्तं भक्तविदोः जनाः भावाभिनय संबद्धात् स्थायी भावांस्तथा बुधाः आस्वादयन्ति मनसा तस्मान्नाट्यरसाः स्मृताः। एतौ द्वौ श्लोकौ अपि अनुवंश्य श्लोकौ भवताः। रसेभ्यः भावानाम् अभिनिवृत्तिः उत भावेभ्यः रसानाम् अभिनिवृत्तिः तद्वर्णयत। क्वचिद् वदन्ति यत् परस्पर संबद्धात् रसानाम् अभिनिवृत्तिः भवति, परन्तु अयम् एव अभिप्रायः न युक्तियुक्तः भवति। किमर्थमित्युक्ते एवं दृश्यते यत् भावेभ्यः रसानाम् अभिनिवृत्तिः इत्युक्ते उत्पत्तिः जायते, न तु रसेभ्यः रसानाम् उत्पत्तिः। अतः उच्यते यथा नानाभिनय संबद्धान् भावयन्ति रसानिमान् यस्मात् तस्मादमी भावाः विज्ञेयाः नाट्ययोक्तृभिः। भावाः के? यथा नानाविध द्रव्य संयोगात् व्यंजनम् उत्पद्यते तद्वत् भावाः रस संयोगात् रसान् भावयन्ति तस्मात् ते भावाः इत्यपि वदन्ति। यथा नाना द्रव्यैर्बहुर्विधै व्यंजनं भाव्यते यथा एवं भावा भावयन्ति रसानभिनयैः सह। कीदृशः रसः? रस नैव भवति भावहीन रसः। कीदृशः रसः? रसः भवति भावयुक्त रसः। अभिनयः कदा अभिनयः भवति? रसभावयोः सिद्धिर्भवति चेत्। कौ द्वौ भावितौ भवतः? कथं भावितौ भवतः? व्यंजनौषधि संयोगाद् विना यथा अन्नात् स्वादुः नैव जायते
औषधि अपि अस्वादुजनका भवति तथैव रसभावौ उभावपि परस्परं नैव भावितौ भवताः उभावपि उभौ भावितौ कारयताः तद्वत् बीजाद् वृक्षः वृक्षात् पुष्पं पुष्पात् फलं फलाद् बीजं बीजपूर्ण फल बीजात् पुष्पस्य उत्पत्तिर्जायते तथैव मूलस्वरूपरसेभ्यः भावाः व्यवस्थिताः भवन्ति यथा व्यञ्जनौषधि संयोगो यथान्नं स्वादुतां नयेत् एवं भावाः रसाश्चैव भावयन्ति परस्परम् यथा बीजाद् भवेद् वृक्षो वृक्षात् पुष्पं फलं तथा तथा मूलं रसा सर्वे तेभ्यो भावाः व्यवस्थिताः रसानाम् उत्पत्तिमूलकाः कति रसाः सन्ति चत्वारः उत्पत्तिमूलकरसाणाम् अन्यनाम किम् रूपकमूलकरसः उत्पत्तिमूलकाः इत्युक्ते रूपकमूलकाः रसाः के भवन्ति शृंगार रौद्र वीर विभत्साः इति यथा शृंगारो रौद्रो वीरो विभत्सः इति अद्य एतावत् पर्यन्तं तृतीय भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः चतुर्थ भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।